वशिष्पाद्ममदाभव ॐ ह्रीं श्रीं दुं दुर्गायै सं सर्वेश्वरकारुण्यब्रह्म वशिष्पाद्मुक्ता भव। ॐ ऐं ह्रीं क्लीं नमः शिवाय वेदकवचस्वरूपिणे ब्रह्म वशिष्पाद्मुक्ता भव। ॐ क्रीं काले काले हरं भट् स्वाहा ऋग्वेदस्वरूपिणे ब्रह्म वशिष्पाद्मुक्ता भव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी सरस्वती स्वरूपिणे त्रिगुणात्मिका दुर्गादेव्यै नमः। इत्येवमिमां मन्त्रान्ति पठित्वा परमेश्वरं चण्डीपाठं चण्डीपाठं करोति यस्मात्मानं देवं चैव दातारं क्षीणं कुर्यान्न संशयः। श्रीदुर्गार्पणमस्तु। चण्डीकवचस्य ब्रह्मर्षिमुण्डादेवतङ्गसन्न्यासक्तमातरो बीजं दिग्बन्धदेवता सत्त्वं श्रीजगदम्बा प्रीत्यर्थे सरस्वती पाठङ्गते विनियोगः। नमः चण्डिकायै। मार्कण्डेय उवाच। ॐ यद्गुह्यं परमं लोके सर्वक्षागणमृणां यन्न कचिदाख्यातं तन्मे ब्रूहि वेदाम। ब्रह्मोवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुनं त्रिशृणु मामने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डि चतुर्थकं पञ्चमस्कन्दमातेति षष्ठं कात्यायनीति सप्तमं कालरात्रीति महागौरीति चाष्टमं नमस्ते जनं दुर्गा प्रकृता स्मितानि तानि नामानि ब्रह्मणि महात्मना अग्नादय मानसोत्तम विष्मादुर्गमे चैव यादा शरणं गता नैत्तेषां जायते किञ्चित् स्मरणसङ्गणे नापतन्ते पश्यामि शोकतो वयं नहि यस्तु भक्त्या स्मरतानूनं तेषां कौमारी शिखवान् लक्ष्मी पद्मासना देवी पद्मस्तारि पिता श्वेतरूपधरा देवी ईश्वरी विश्वानाभ्रांसमारूढा सर्वाभरणभूषिता इत्यता मातरा सर्वा सर्वयुगसमन्विता नार्माणशोभटनारत्नोपशोभिता दृश्यन्ते रत्नामारूढा देव्यग्रोत्समाकुला शकमञ्चक्रं गदां शक्तिबलं संसरायुधं विघटिकं तोमुरं च परशुं पाशमेव च प्रदातं त्रिशूलं च साङ्गमावतपदं दैत्यानामदेहनाशाय भक्तानामभयाय च धार्यन्तदानि तं देवानां च हिताय वै। नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि। त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिनी प्राच्यां रक्ष प्रतीच्यां प्राच्यां रक्षतु मामेन्द्रियाग्नेयामग्निदेवता दक्षिणेवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद्वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐशानां च शूलधारिणी ऊर्ध्वं ब्रह्माणि मे चेदुमामूर्ध्नि व्यवस्थिनी त्रिनेत्रा च भ्रूर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ रालिकालिका रक्षेत कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिकाधरे चामृतकला जिह्वायां च सरस्वती चन्तान् रचित कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चन्द्रघण्टा च महामाये च तालुके कामाक्षी च मुखं रक्षेद्वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिकण्ठे नलिकां नरगोवरी स्कन्धयो खड्गिनी रक्षेद्बाहु मे वज्रधारिणी सुचस्योर्धनी रक्षेदम्बिका चाङ्गुलीषु जनकाञ्चोलेषु रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी रक्तनाशिनी अति ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरिता पूतना कामि कामेशं मुदं गुदेमैषवाहिनी कट्टां भगवती रक्षे जानुनि विन्ध्यवासिनी जङ्गे मावला रक्षेत् सर्वकामप्रदायिनी गुल्फयो नारसिंही च पादपृष्ठदूतै रक्षेत् पाददलवासिनी नकान्तशाकराली सगचैव शाञ्चैव ऊर्ध्वकेशिनी नोमकुवेशकुबेरितजम्बागीश्वरिता रक्तमजावसामांसनस्तिमेधांसि पार्वचन्द्राणि कालरात्रि च वेदा मुकुटमुकुटेश्वरी पद्मावती पद्मकोशे कविचूडामणि ज्वालं कनकज्वालं वेदा सर्वसन्धिषु रक्षे प्राणप्राणं च समानकं वचदाचं रक्षेत् प्राणं कल्याणं शोभनस्य रूपे च गन्धे च सप्तस्पर्शयोगिनी सत्त्वं रजस्तमश्चैव कृष्णहरिणि धर्मरचिते वैष्णवी च कीर्तिं च लक्ष्मीं च धर्मिद्यं च गृणे गोत्रमित्राणि मे रक्षेत् पशून् मे चण्डिके पुत्रान् महालक्ष्मी भार्यां रक्षित भैरवी। वृन्दानुसदारजन मार्गं जीवकृता राजवारि महालक्ष्मी विजयपाद सर्वदा रक्षायनं ते सानुवचितं कवचेन तत् सर्वलक्ष्मी देवी सर्जयन्ति सर्वपापने पदमगमन गच्छति यदि चोमात्मकजनामृतन्दमेतरे तत्र तद्लाभज विजय सर्वकामके विजयते कामं तं तं प्राप्नोति निजं याशं वैरमेश्वरं मदलं रामसिते भूतले निर्वय जायते मर्त संग्रामेश्वर पराजित विजय कवचनामृत यद्विषमभिचराणि सर्वाणि मन्त्राणि भूतले भूचरा खेचरा च विचरा च उपदेशिका च पूजा डाकिनी शाकिनी अंतरिक्ष राज घोरा टिकानी च मायवरा ग्रह भूत बिजा च गंधर्व च ब्रह्मरा च वेदल कुष्माण भैरवादि सन्ति दशनाथ च कवचरति सन्ति मानव तेजोवृत्ति स्वविकृति मणित भूतले च पिशब्दं कृत्वा तु कवचं पराजमद मूलं दते सर्वान् कारणं पुरुषनित्यं लभते परमं रूपं शिवेन समुदते। ओम स्वस्ति श्री दुर्गार्पणमस्तु श्री अर्घासुतमन्त्रस्य चन्द श्रीमहालक्ष्मी देवता श्रीतमप्रति भद्रकाली कुमार दुर्गा च शिवाय जय तम देवी चामुंडे जय भूतादि हरण जय सर्वगति देवी कालरात्रि नमस्ते मधुकट विदादि विदादि नमः रूपम जय शो दे दिशो जय महिषासुर निराशि प्रदानं सुखदे नमः रूपम जय जय देवी शो दे दिशो जय देवी विजय देवी चरण विनाश रूपम जय जय शो दे दिशो जय अजिंद रूप चरित अजिंद रूप चरित सर्व विनाश रूपम जय जय शो दे दिशो जय देवी सर्वदा भक्त चंडिका रूपम जय जय शो दे दिशो जय देवी ओम श्री ज्ञानदेवाय ओम श्री स्तोत्रं वै चण्डिका यजतजगुं जगासितमापिनजपुण्यतामितामन्यन्तरां सोऽपि च माप्नोति सर्वेण संसारे स्वयं चतुर्दशमष्टम्यां समाहितः तथा ते परिगणादिनादिरूपेण कैलिनमादिमेन कीर्तिं लामिदायेन संस्मरणं सचितसगणा सोऽपि गन्धर्व जायते न चैवापटतस्तास्य भयं कापि जायते न मृत्युवशं याति मृतमोक्षमाप्नोति गतो प्रारम्भिक न कुर्वाणि विलासरे ततो गते विसंपरमिदं प्रारम्भितवते हि भगवति जयति किञ्चित् ओम स्वस्ति श्री दुर्गार्पणमस्तु। ओम देवता दुर्गार्पणमस्तु। विश्वेश्वरं ब्रह्मोवाच स्वाहा तं सुधा तमयि पृष्ठकार सुरात्मक सुधा तमचरितमात्मिका आदमादरस्ता चिन्त्यायानुचार विषयता त्वमे सन्ध्या विदितो देवी जननीवरा त्वयि ददार देवी शं त्वयि सृजिते जगत् त्वयि देवी त्वं सर्वदा विष्णुरूपा सिद्धरूपा च परणे तस्य रूपा चतुर्स्य गणमे महाविद्या महावेदमाभवति महादेवी सरस्वती महासुरी प्रकृतिं च सर्वस्य गुणत्रये वायुकालत्रे महारात्रे मुहूर्ते च तरुणास्वं श्री स्वामीश्वरी स्वां भवस्तं भूतलक्षणा लज्जा पुष्टा तुषितं शान्ति शरणे घोड़ा कदरी जगन्नाथ। खड्गनिशापनि सुन्दरी परापराणां परमात्मेव परमेश्वरी। यच्च किञ्चित् क्वचित् वस्तु सततत्वाखिलात्मके सर्वस्या शक्तिः सा त्वं किं स्ते सदा या त्वं जगत्सरिता जगत्पतिः यो जगद्मित्रावशं नीतयस्त्वां मे सुरसरिविष्णुक्रमेशानमेव च कार्यदास्ते यदुतस्त्वां कस्तोत्तमं शक्तिमान् भवेत् संस्था स्वामी नियतमजदूरगर्भोदजगतामसन्तु मे त्वमहासुरौ। श्रीदुर्गार्पणमस्तु। ॐ सर्वे वै देवा देवदुर्गासितमा देवी तमसा प्रीतं ब्रह्मस्वरूपिणे मत्तपुरुष प्रकृतिपुरुषात्मकं विज्ञानं ब्रह्मा ब्रह्मणि वेदितव्यामञ्भूविदोऽहम् अविद्यामविद्यामजामनुजामदचूर्ध्वं च तिर्जामजामधं नाम राशिजगमनिवसुनां दशा ज्वलन्ति वैरोचने दुर्गां देवीं शरणं प्रपद्य महेश्वरनाक्षेत्रे ते नमः मातृमकरसुतिमतिमसुहास मातृषा परमेन्द्रपरभागसकशाङ्कुशधर्माणदेशा विषयमासुखं नमस्ते भगवती सोमवा सोमवा शैषा।